Namaste, myself Sabyasachi, 12 years old, Bhagya Sukta. Om Bhrataragnim Bhratarindragum Havamahe Bhratarmitra Varuna Bhratarashvina Bhratarbhagam Bhushanam Brahmanaspatim Bhratas Somamutaruddragum Huvema Bhratarjitam Bhagamugragum Huvema Vayam Putramaditeryo Vidarta आद्रश्चिद्यं मन्यमानस्तुरश्चित् राजाचिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधः भगेमां दियमुदवददन्नः भगप्रणोजनय गोभिरश्वैः भगप्रणृभिर्नृवन्तस्याम उतेदानीं भगवन्तस्याम उत प्रपित्व उत मध्ये अह्ना उतोदिता भगवन्सूयस्य वयं देवानागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवाः तेन वयं भगवन्तस्याम तं द्वा भग सर्व इज्जो हवीमि स नो भगपुर एता भवेह समद्वरायोषसो नमन्ता दधिक्रवे वसुचये पदाय अर्वाजीनं वसुविदं भगन्नः रथमिवाश्वावाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासः वीरमतीर्सदमुच्चन्तु भद्राः घृतं दुहाना विश्वतः प्रपीणाः यूयं वात स्वस्तिभिः सदा नः यो माग्ने भागिनगुं सन्तमता भागं जिगीरशति अभागमग्ने तं गुरु मामग्ने भागिनं गुरु ॐ शान्तिः शान्तिः शान्तिः।